आम् व्याकरणे गुणकार्यं नाम किम् इति पश्यामः. बहु सुलभम्. इ इत्यस्य स्थाने ए आगमनम्, उ उ इत्यस्य स्था इत्येतयोः स्थाने ओ इति वर्णस्य आगमनम्, ऋ इत्येतयोः स्थाने अर् इति वर्णसमूहस्य आगमनं गुणकार्यम् इत्युच्यते. तावदेव. अत्र कदा कदा गुणः भवति, कदा कदा न भवति इति भिन्नः विचारः, परन्तु गुणकार्यं नाम इदं मात्रम्.